विष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्ड। ब्रह्मविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं। व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायण नारायण नारायण। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः।